इदानीं किम् अभवत् इदानीम् अण् प्रत्ययः भवति तर्हि पणिन् इति शब्दः पणिन् इति शब्दात् तस्य गोत्रापत्यम् इत्यर्थे इन् प्रत्ययः अभवत् इन् प्रत्ययेन किम् अभवत् इत्युक्तं तत्र पणिन् अ इति अभवत् तत्र पणिन् अ इत्यत्र पणिन् अ इत्यत्र तस्तद्धिते इति सूत्रेण टिलोपः भवितुम् अर्हति स्म टिलोपः भवितुम् अर्हति स्म तस्य पुनः अनेन सूत्रेण केन सूत्रेण गाधि विदधि केशि गणि पणिनश्च इति सूत्रेण तस्य निषेधः नास्ति तत्र प्रकृतिभावः विधीयते निषेधः इति नास्ति अर्थात् एतेभ्यः शब्देभ्यः अण् प्रत्यये परे प्रकृत्या स्युः इति उक्तं तर्हि प्रकृतिभावः भवति तर्हि तावत्पर्यन्तम् उक्तम् इदानीं तर्हि अण् प्रत्यय तदनन्तरं पुनः इदानीं किं भवति युवापत्यम् इत्यर्थे ततः यूनि पाणिन शब्दः पाणिन् इति शब्दः पाणिन् इति शब्दे किं भवति तत्र पाणिन् इति शब्दात् इञ् प्रत्ययः भवति पाणिनः इति शब्दः आगतः तस्य पाणिनशब्दात् इञ् प्रत्ययः गोत्रापत्यं तस्य गोत्रापत्यं ततः युवापत्यम् इति पाणिनः तत् पाणिनः इति तस्य गोत्रापत्यम् इति पाणिनः पुनः तस्य युवापत्यं ततः युवापत्यम् इत्यर्थे इञ् प्रत्ययः इञ् प्रत्ययः भवति तर्हि पाणिनिः इति रूपं भवति पाणिनिः इति रूपं भवति तत्र इञ् प्रत्ययः भवति अण् प्रत्ययान्तशब्दः अण् प्रत्ययान्तशब्दात् इञ् प्रत्ययः इञ् प्रत्ययः पाणिनि इति शब्दः शब्दः इदानीं तत्र समाप्तः पाणिनि इति शब्दः भवति तर्हि कथं भवति पणनं पणः पणः पणधातु पणधातोः कप्रत्ययः कप्रत्ययस्य पुनः ककारस्य संज्ञालोपः पण सो अस्य अस्ति इति पणि तदनन्तरं तस्य गोत्रापत्यमिति पाणिनः तस्य युवापत्यम् इत्यर्थे इञ् प्रत्यये पाणिनि इति शब्दः भवति एतावत्पर्यन्तं पाणिनि इति शब्दः तर्हि पाणिनः पणि इत्यस्य युवापत्यं पाणिनि इति अर्थात् तस्य समाजे बहु स्तवनमासीत् इति मूलशब्दः पणधातुतः निष्पन्नः अस्ति अथवा पाणिनि क्रयविक्रयं करोति स्म इत्यर्थे पाणिनि नास्ति पणधातोः सोऽपि अर्थः अस्ति द्यूतव्यवहारः अपि अस्ति पणधातोः द्यूतव्यवहारे अपि पणधातोः प्रयोगः अस्ति तर्हि पाणिनेः तथा प्रयोगः नास्ति तथा अर्थः नास्ति क्रयविक्रयव्यवहारः केनापि मम पाणिनि एवं बैंक पाणिनेः पिता बैंक व्यवहारं करोति स्म इति क्रयविक्रयव्यवहारं करोति स्म तेन कारणेन पाणिनः इत्युक्ते क्रयविक्रयव्यवहारं करोति स्म तर्हि तस्य बैंकर् आसीत् पाणिनेः पिता पाणिनि इति शब्दः आगतः इति यदा वदति पणधातोः स्तवनार्थे अस्ति अस्तु अग्रिमं सूत्रं प्रति गच्छामः ण्य
क्षत्रियार्षनितो यूनि लुगणियोः इति सूत्रम्। ण्य क्षत्रिय आर्षनितः यूनि लुगणियोः इति अग्रिमं सूत्रम्। ण्य इति ण्यप्रत्ययान्त क्षत्रिय गोत्र प्रत्ययान्त ऋष्य अभिधायिनः ऋषिवाचक शब्दाः गोत्र प्रत्ययान्तात् ञितश्च परयोः युवाभिधायिनः युवाभिधायिनोः अणियोः अण इञ् एतयोः लुक् स्यात् इति सूत्रार्थः। ण्यक्षत्रियार्षनितः यूनि लुक् अणियोः इति पदच्छेदः। पदच्छेदः स्पष्टः। नक्षत्रियार्षनितः यूनि लुक् अणियोः इति पदच्छेदः। किं किमस्ति? ण्यप्रत्ययान्तः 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 पुनः किं किमस्ति? ण्यप्रत्ययान्तः क्षत्रियवाची गोत्रप्रत्ययान्तः ऋषिवाची गोत्रप्रत्ययान्तः ञ इत्सप्तक प्रत्ययाः एतेभ्यः परे युवापत्यम् इत्यर्थे विहित अण् प्रत्ययस्य तथा इञ् प्रत्ययस्य च किं भवति? लुक् लोपः भवति। अर्थात् युवापत्यार्थे विहितस्य अणः इञः च किं भवति? लुक् लोपः भवति इत्यर्थः। लुक् लोपः भवति इत्यर्थः। युवापत्ये गोत्रप्रत्ययान्तात् युवापत्ये विहितस्य अणः इञः च लुक् लोपः भवति इत्यर्थः। सामान्यं सूत्रमस्ति, किञ्चित् दीर्घार्थः अस्ति, कारण अन्य भिन्न विवरणं। ण्यप्रत्ययान्तात् क्षत्रियगोत्रप्रत्ययान्तात् ऋषिवाची गोत्रप्रत्ययान्तात् पुनः किमस्ति? ञ इत्सप्तक प्रत्ययान्तात् अनन्तरं तादृशशब्देभ्यः किं भवति? युवापत्यम् इत्यर्थे सूत्रं तु पूर्णतः स्वतः अर्थपूर्णं सूत्रम्, अनुवर्तेः आवश्यकता नास्ति। ण्यप्रत्ययान्त गोत्रप्रत्ययान्त क्षत्रियवाची गोत्रप्रत्ययान्त ऋषिवाची गोत्रप्रत्ययान्त ञ इत्सप्तक गोत्रप्रत्ययान्त शब्देभ्यः तदेव ण्यश्च क्षत्रियश्च आर्षश्च ञिच्च इति नक्षत्रियार्षनित्। तस्मात् नक्षत्रियार्षनितः इति नक्षत्रियार्षनितः इति भवति। तर्हि एवं लुक् लोपः भवति इति उक्तम्। ण्यप्रत्ययान्तस्य उदाहरणमस्ति कौरव्यः इति शब्दः। ण्यप्रत्ययान्तस्य उदाहरणमस्ति कौरव्यः इति। वयं जानीमः तत्सर्वं वयं पूर्वं कृतवन्तः। कृतं सूत्रमस्ति एतत् सर्वं कुरु शब्दात् ण्यप्रत्ययः भवति। कुर्वादिभ्यो ण्यः इति सूत्रम्। इदानीम् अहं प्रक्रियां पुनः विवरणं न करोमि, भवन्तः जानन्ति, तद्वयम् इदानीमेव पठितवन्तः। कुर्वादिभ्यो नः इति कुरुशब्दात् ण्यप्रत्ययः या भवति कुरु या ओर् गुणः इति गुणः कुरो या आदिवृद्धि कौरो या वान्तोयि प्रत्यये अवादेशे कौरव्य इति रूपं भवति। कौरव्यः पिता तत्र गोत्रप्रत्ययान्तः शब्दः कौरव्यः, तस्य अपत्यम् अर्थात् युवापत्यम् इत्यर्थे कौरव्यशब्दात् कौरव्यः पुत्रः
कौरव्यस्य अपत्यं युवा इत्यर्थे अत इञ् इति सूत्रेण इञ् प्रत्ययः भवति। कौरव्यशब्दः ण्यप्रत्ययान्तः, कौरव्यशब्दः ण्यप्रत्ययान्तः, ण्यप्रत्ययान्तात् कौरव्यशब्दात् युवा अपत्यम् इत्यर्थे अत इञ् इति सूत्रेण इञ् प्रत्ययः भवति। तस्य इञ् प्रत्ययस्य अनेन सूत्रेण लुक् लोपः भवति। पश्यतु तत्र कौरव्यशब्दः ण्यप्रत्ययान्तः, तर्हि ण्यप्रत्ययान्तः कौरव्यशब्दः, कौरव्यशब्दात् अत इञ् इति इञ् युवापत्यं, तर्हि तस्य इञ् प्रत्ययस्य लुक् लोपः भवति चेत् तत्र उभयमपि समानं। कौरव्यः पिता, कौरव्यः पुत्रः, द्वयोरपि कौरव्यशब्दः एव भवति। पश्यतु, कौरव्यः पिता, कौरव्यः पुत्रः, कारण सर्वं समानं। यदा श्वाभल्कः पिता, श्वाभल्कः पुत्रः, श्वाभल्कः इति शब्दः, श्वाभल्कशब्दः द्वितीयम् उदाहरणं। क्षत्रियवाची इत्यस्य उदाहरणमस्ति श्वाभल्कः। ऋष्यन्धकवृष्णिकुरुभ्यश्च इति सूत्रं स्मरतु। ऋष्यन्धकवृष्णिकुरुभ्यश्च श्वभल्कशब्दात् अण्प्रत्ययान्तः शब्दः श्वाभल्कः, गोत्रापत्यं। श्वाभल्कः, श्वाभल्कः पिता, श्वाभल्कः पिता, श्वाभल्कः पिता, तस्य अपत्यं युवापत्यम् इत्यर्थे श्वाभल्कशब्दात् अत इञ् इति इञ् प्रत्ययः भवति। तस्य इञ् प्रत्ययस्य अनेन सूत्रेण लुक् लोप, इस सूत्र से लोप हो जाएगा। श्वाभल्क इति पिता, श्वाभल्कः पिता, तस्य अपत्यम् इत्युक्ते युवापत्यं। युवापत्यम् इत्यर्थे श्वाभल्कशब्दात् इञ् प्रत्ययः, तस्य इञ् प्रत्ययस्य नक्षत्रीय इति अनेन सूत्रेण लुक् लोपः। तर्हि श्वाभल्कः पिता, श्वाभल्कः पुत्रः, द्वयोरपि एक एव नाम। श्वाभल्कः पिता, श्वाभल्कः पुत्रः, कारण प्रत्ययस्य लोपः जातः, लुक् लोपः जातः। ऋषिवाचकशब्दस्य उदाहरणम्। ऋषिवाचकशब्दस्य उदाहरणम् एवमेव। वासिष्ठः, वासिष्ठः, इदानीं पूर्णं विवरणं न करोमि। वसिष्ठशब्दः, वसिष्ठशब्दात् ऋष्यन्तकवृष्णिकुरुभ्यश्च इति अण्। वासिष्ठशब्दः, वासिष्ठः पिता, पुनः वासिष्ठशब्दात् इञ् भवति, तस्य लुक् लोपः। वासिष्ठः पुत्रः। पुनः किमस्ति? ञित्, ञित् इत्यस्य उदाहरणमस्ति तैकायनिः, तैकायनिः। तिकादिभ्यः फिञ्, तिकादिभ्यः फिञ् स्मरति, वयं पूर्वं कृतवन्तः, तेन तैकायनि इति रूपं भवति। तैकायनि, तिका, तिकस्य, तिकस्य अपत्यं, गोत्रापत्यम् इत्यर्थे, तिकस्य गोत्रापत्यम् इत्यर्थे तैकायनि इति शब्दः। तैकायनि शब्दः अपि एवमेव। तैकायनिः पिता, तैकायनिः पुत्रः, तैकायनिः पिता अस्ति, तैकायनि, तस्य युवापत्यमपि तैकायनि। तिकादिभ्यः फिन्, तस्य अपत्यम् इत्यर्थे तत्र अण् प्रत्ययः भवति। तिका, तैकायनि शब्दात् अण् प्रत्ययः भवति, परन्तु तैकायनि शब्दः ञित् अस्ति। ञित् अस्ति इति कृत्वा तस्य युवापत्यम् इत्यर्थे, तस्य युवापत्यम् इत्यर्थे यः अण् प्रत्ययः भवति, तस्य अण् प्रत्ययस्य अनेन सूत्रेण लुक् लोपः भवति। तर्हि सर्वेषामपि उदाहरणानि अत्र आगतानि। के के शब्दाः? ण्यन्त गोत्रापत्यस्य अभवत्
पुनः ण्यप्रत्ययान्तस्य भवति गोत्रप्रत्ययान्त क्षत्रिय गोत्रप्रत्यय ऋषिवाचि गोत्र ञित् सर्व उदाहरणानि उक्तानि येभ्यः इति किम् इदानीं प्रत्युदाहरणानि उच्यन्ते येभ्यः इति किम् अर्थात् ण्यक्षत्रियार्थ पित ण्यक्षत्रियार्थ ञितः केवलम् एतेषां किमर्थम् येभ्यः इति किम् तर्हि एतेषां भिन्नं यदा आगच्छति तत्र तु न भवेत् यदा उदाहरणं तत्र अस्ति शिवाद्यण् शिवाद्यण् शिवादिभ्यो अण् इति अर्थे अण् प्रत्ययान्तः शब्दः भवति परन्तु तत्र क्षत्रियार्थः नास्ति अथवा ण्यप्रत्ययान्तः नास्ति अनन्तरं ऋषिवाचकः नास्ति तेन कारणेन तत्र किं भवति तत्र अयं निषेधः नास्ति लुकुलोपः नास्ति तदेव प्रत्युदाहरणं कौहडः इति शब्दः कुहडः कुहडस्य अपत्यं गोत्रापत्यं कौहडः कौहड कौहडः पिता कौहड शब्दस्य युवापत्यम् इत्यर्थे ततः इञ् यत्र सर्वं दत्तमस्ति पश्यतु कौहडः पिता ततः इञ् अत इञ् तर्हि इञ् प्रत्ययः तत्र इञ् प्रत्ययस्य लुक्लोपः न भवेत् कारणं येभ्यः इति क्षत्रिय आर्षजित इति तत्र अस्ति तद्विहाय अन्यत्र अयं नियमः नास्ति तेन कारणेन कौहडस्य युवापत्यं कौहडी कोऽपि कस्यापि नाम अस्ति कुहडः इति पिता कस्यापि कौहडः गोत्रापत्यं कश्चन कुहडो नाम कश्चन तस्य गोत्रापत्यं कौहडः तस्य अपत्यम् इत्युक्ते युवापत्यं कौहडी यूनि किं युवापत्यम् इति किमर्थं तत्र उक्तम् अन्य अर्थेषु न भवति यदा गोत्रापत्यप्रत्ययात् अन्येपि शब्दाः भवन्ति तस्य छात्राः इत्यादि वयं पूर्वं पठितवन्तः फाण्डाहृदि इत्यादिकं वयं पठितवन्तः न तत्र किं वदति फाण्डाहृदि अस्ति तत्र एवं भिन्नभिन्नशब्दाः तस्य छात्राः इति गौचुकायनः इत्यादिकं वयं पठितवन्तः तर्हि एवं तत्र युवापत्यम् इत्यर्थे भवति वामरथ्यस्य छात्राः वामरथाः तत्र छात्राः इत्यर्थे तथा अयं नियमः इति अणः लुक् न भवति इति अणः लुक् न भवति वामरथ्य इति वामरथ्यस्य छात्राः इत्यर्थे कण्वादिभ्यो गोत्रे इति छ अपवादः अण् प्रत्ययः भवति वामरथ्य शब्दात् अण् प्रत्ययः भवति केन सूत्रेण कण्वादिभ्यो गोत्रे तस्य लुक् तत्र किमर्थं तत्र युवार्थकत्वं नास्ति युवापत्यम् इत्यर्थे नास्ति छात्राः इत्यर्थे अस्ति तेन कारणेन वामरथ्यस्य छात्राः इत्यर्थे तत्र किं न भवति तत्र अयं लुक् लोपः न भवेत् इत्यर्थः अनन्तरं तत्रापि एवं नियमः अस्ति आर्षग्रहणेन किं तत्र प्रतिपदोक्तस्य ऋष्यणः एव ग्रहणात् ऋषिवाचकशब्देभ्यः उक्तं प्रसिद्ध प्रतिपदोक्तमस्ति आर्षग्रहणेन प्रतिपदोक्तस्य ऋष्यणः अर्थात् वसिष्ठस्य नाम स्वीकृत्य यत्र अण् उक्तं विश्वामित्रस्य नाम स्वीकृत्य यत्र अण् उक्तं तेभ्यः तादृश अणः एव ग्रहणं भवति अत्र अन्येषां न अन्येषां ऋषीणां न आर्षग्रहणेन प्रसिद्ध ऋषयः भवन्ति यदा वसिष्ठः विश्वामित्रः इत्यादि वयं यदा पाणिनि अपि ऋषि इति वयं वदामः परन्तु पाणिनि ऋषि इति प्रसिद्ध तादृश ऋषि नास्ति पाणिनिं यदा वयं वदामः पाणिनिमुनिं नमस्कृत्य इत्यादिकं वयं वदामः परन्तु पाणिनिः यदा तादृश कैटेगरी ऋषि नास्ति यदा वसिष्ठः विश्वामित्रः अत्रि अगस्ती इत्यादि अस्माकं हरे कृष्ण अगस्ती नास्ति अगस्ती इत्यादि एवम् अस्ति
तादृश ऋषिवाचकानां तथा नास्ति। तर्हि तादृश ऋषिवाचकानां तेन कारणेन किम् अस्ति पश्यतु, पाणिनिना प्रोक्तं पाणिनीयं, पश्यतु पाणिनिना प्रोक्तम् इति पाणिनीयं कथमस्ति तत्र पाणिनि शब्दः, तत्र वृद्धाच्छ इति सूत्रेण छ प्रत्ययः, एतद् अग्रे वदति पाणिनीयः। तत्र कथमस्ति प्रक्रियां पश्यतु एकवारं। तेन किं नास्ति तत्र तत्र पाणिन् इति शब्दः, तस्य पुत्रः पाणिनि, तत् वयं पाणिन इति वयं स्मृतवन्तः पूर्वं। तत्र वृद्धाच्छः इति सूत्रेण छ प्रत्ययः भवति। प्रोक्तार्थे पाणिनीय शब्दः तदधीते तद्वेत इति तदेवं कुर्मः वयम्। इदानीं वयं तस्मिन् विषये किञ्चित् श्वः विवरणं करोमि, किञ्चित् दीर्घविवरणं किञ्चित् करणीयमस्ति। तर्हि अत्र वयम् इदानीं पश्यतु, वामरथ्यस्य छात्राः वामरथाः इत्यणः लुप्तो न भवति। आर्षग्रहणेन प्रतिपदोक्तस्य ऋष्यणः एव ग्रहणात् पाणिनिना प्रोक्तं पाणिनीयम् इति। वृद्धार्थः इति छ प्रत्ययः तत्र भवति। इनश्च इति अण तु न, गोत्रेयः इञ् तदन्तादिति वक्ष्यमाणत्वात् इति। अत्र वयम् इदानीं तिष्ठामः।